श्री स्वामी समर्थ। ओम ग गणपते नमहा। आज अंगारकी चतुर्थी। अंगारिका हा शब्द संस्कृतातून लाल अंगारासारखा किंवा मंगळग्रहाशी संबंधित म्हणून घेता येतो. या दिवसाचा मंगल आणि चतुर्थी याचा संगम विशेष फलदायी मानला जातो. एक कथा सांगते की अंगारक अनेक वर्ष गणेशाची आराधना करत असतो आणि गणेश त्याला वर देतात की जो मानव अंगारकी चतुर्थी व्रत करेल त्याच्या सर्व इच्छा पूर्ण होतील. म्हणूनच या दिवशी व्रत जपणे अत्यंत फलदायी मानले जाते. विघ्न विनायकाची कृपा आणि संकटमोचनाचा प्रभाव. या व्रतात गणेशापुढे पूर्ण श्रद्धा आणि भक्तिपूर्वक व्रत करून भक्त जीवनातील सर्व विघ्न नष्ट व्हावेत अशी अपेक्षा करतात. या व्रतामुळे आरोग्य, आर्थिक समृद्धी, दृढ इच्छाशक्ती आणि आनंद प्राप्त होतो. भक्तांच्या हृदयातील मनोकामना देखील पूर्ण होतात असे मानले जाते. मंगळवारी येणारी संकष्ट चतुर्थी ही ह्या वर्षातली पहिला अंगारकी योग असल्याने आपल्याही काही मनोकामना पूर्ण होण्यासाठी अथवा महत्त्वाचे कार्य मार्गी लागण्यासाठी इच्छुकांनी अंगारिकाचा उपवास अवश्य करावा. कारण आज ब्रह्मांडातील मंगल ग्रहाचा पुण्य लहरी एक पटीने पृथ्वीकडे आकर्षित होत असतो. त्यामुळे उपवास करणाऱ्यास त्या पुण्यलहरीचा निश्चितच फायदा होतो. आजच्या दिवशी खालील श्लोक म्हणून चंद्रदर्शन करून, श्री मंगल चांडिका स्तोत्र पठण करून व श्री गणपती अथर्वशीर्षाची शक्य तितकी आवर्तने करूनच उपवास सोडावा. तसेच चतुर्थीचा उपवास चंद्रदर्शन करून त्या दिवशी सोडणे केव्हाही सोयीस्कर किंवा शास्त्रानुसार योग्य होय. आज चंद्रोदय आहे 9 वाजून 13 मिनिटांनी, तर अंगारकी चतुर्थी दिवशी हा श्लोक म्हणावा. गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायकं संकष्टहर मे देवं गृहाणार्घ्यं नमस्तुते. कृष्णपक्षे चतुर्थ्यां तु संपूजितं विद्युद्वये क्षिप्रं प्रसीद देवेश अंगारकाय नमस्तुते. म्हणजेच गणेशाय नमस्तुभ्यम सर्व प्रदायकम हा श्री गणेशाच्या उपासनेसाठी अत्यंत प्रभावी आणि शुभ मानला जातो. विशेषतः अंगारकी संकष्ट चतुर्थीच्या दिवशी या मंत्राचा जप केल्यास अनेक लाभ मिळू शकतात. या मंत्राचा अर्थ गणेशाय नमस्तुभ्यम सर्वसिद्धी प्रदायकम म्हणजेच श्री गणेश सर्व सिद्धी प्रदान करणारे आहेत. या मंत्राच्या जपामुळे जीवनातील सर्व कार्यात यश प्राप्त होते. संकष्ट हरमे देवम या भागामुळे संकटाचे निवारण होते. श्री गणेश विघ्नहर्ता असल्यामुळे त्यांच्या उपासनेने जीवनातील अडथळे दूर होतात. जेव्हा संकष्ट चतुर्थी मंगळवारी येते तेव्हा ती अंगारकी चतुर्थी म्हणून ओळखली जाते. या दिवशी उपवास, पूजा, मंत्रजप केल्यास विशेष फलप्राप्ती होते. भगवान गणेश आणि हनुमानजी दोघांची कृपा मिळते. या मंत्राच्या नियमित जपामुळे मानसिक शांती मिळते आणि एकाग्रता वाढते. यामुळे जीवनात स्थिरता येते. चला तर मग या मंत्राला सुरुवात करूया. तत्पूर्वी तुम्ही चॅनलवरती नवीन असाल तर चॅनलला लाईक, सबस्क्राईब आणि कमेंटमध्ये ओम ग गणपते नमहा असे लिहा. चला तर मग या मंत्राला सुरुवात करूया. गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृहाणार्घ्यं नमस्तुते. कृष्णपक्षे चतुर्थ्यां तु सम्पूजितं विद्युद्वये क्षिप्रं प्रसीद देवेशो अङ्गारकाय नमस्तुते. गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृहाणार्घ्यं नमस्तुते. कृष्णपक्षे चतुर्थ्यां तु सम्पूजितं विद्युद्वये क्षिप्रं प्रसीद देवेशो अङ्गारकाय नमस्तुते. गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृहाणार्घ्यं नमस्तुते. कृष्णपक्षे चतुर्थ्यां तु सम्पूजितं विद्युद्वये क्षिप्रं प्रसीद देवेशो अङ्गारकाय नमस्तुते. गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं। नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते। गणेशाय नमस्तुभ्यं सर्वसिद्धिप्रदायक। संकष्टहर मे देवं गृणार्घ्यं नमस्तु ते। कृष्णपक्षे चतुर्थार्तु सम्पूजितं विदुद्वये। क्षिप्रं प्रसीद देवेशो अंगारकाय नमस्तु ते।